नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। पानीये विषं दत्त्वा स्वकामुकस्य वधे निगृहीतां ग्रीष्माम् इत्याख्यां मृत्युदण्डाय न्यायालयेन निर्णीता। भारतस्य वाहनरङ्गः 5 वर्षाभ्यन्तरे लोके प्रथमस्थानेषु आगच्छेदिति परिवहन मंत्री श्री नितिन गडकरी। वार्ताः सविस्तरम्। पानीये विषं दत्त्वा स्वकामुकस्य शारोन् राजः इत्याख्यस्य वधे मृत्युदण्डाय निगृहीतां ग्रीष्माम् इत्याख्यां मृत्युदण्डाय न्यायालयेन निर्णीता। केरलेषु मृत्युदण्डं विहिता द्वितीया नारी भवति ग्रीष्मा। आगामि 5 वर्षाभ्यन्तरे भारतस्य वाहनरङ्गः लोके प्रथमस्थानेषु आगच्छेत् इति परिवहनमन्त्री श्री नितिन गडकरी। वाहनमेखलायां 45 दशलक्षं सेवन अवसराः परिकल्पिताः। 22 लक्षं कोटि रूप्यकाणां मूल्ये भारतस्य वाहन निर्माणमेखला तिष्ठतीति स्वयं प्रस्तावनायां निवेदितवान्। भारतेषु निर्मितानां द्विचक्रवाहनानां मोटर्सैकल् वाहनानां च निर्यातं 1/2 परिमितः करोतीति सः प्रस्तावयति। एर्णाकुളം पुरातन KSRTC निस्थानं विस्मृतिं गच्छति। नूतन बस् निस्थानं 3 एकर् परिमितेषु स्थलेषु कारक्कामुरि देशे स्थापयिष्यति इति परिवहनमन्त्री श्री गणेश कुमार, व्यवसायमन्त्री श्री P राजीव महोदयश्च न्यवेदयताम्। नूतन बस् निस्थानं दक्षिण रेल्वे स्टेशन्, दक्षिण मेट्रो स्टेशन् देशस्य च सकाशे एव वर्तते इति विशेषः अपि अस्ति। धन्यवादः।